ऐ स्वात्मानः सहृदयाः सुहृदः माङ्गलिकवचोभिः भवतां हार्दम् अभिनन्दनम्। माङ्गल्यमय्याः वार्तावल्याः एकपञ्चाशं संस्करणं प्रस्तोतुम् अद्य मया सह विराजते सुनीलः जोशी। ज्ञानमयीं चैनां वार्तावलीं सम्यक् प्रवाहयितुं मया सार्धम् अत्र उपतिष्ठते सिद्धिदात्री। सुनील, निःसंशयं वार्तावली तु ज्ञानमयी अस्ति, परं कथं ज्ञानम् अस्माकिनि जीवने अति महत्त्वम् आधत्ते, इदमेव तथ्यं प्रकाशयति अद्यतनं सुभाषितम्। ज्ञानवानेव सुखवान्, ज्ञानवानेव जीवति, ज्ञानवानेव बलवान्, तस्माद् ज्ञानमयो भव। ज्ञानी मनुष्य ही सुखी रहता है, ज्ञानी ही जीवन जीता है और ज्ञानवान ही बलवान भी होता है, इसलिए तुम ज्ञानी बनो। Only a person with knowledge can be happy. He only can truly live and be powerful. So, you be knowledgeable. महर्षिणा वशिष्ठेन योगवासिष्ठग्रन्थे मर्यादापुरुषोत्तमाय श्रीरामाय उपदिष्टमिदं सुवचनं तस्य निःशेषजीवने आधारस्वरूपमेव अवर्तत। आधारो नाम मूलम्, तर्हि आयान्तु निभालयामस्तावत् प्रवाहिवार्तासु किमस्ति दैशिक वैदेशिक नानाविधघटनानां मूलम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अमेरिकीय संसदः संयुक्तसत्रं सम्बोधितम्। इतः पूर्वं प्रधानमन्त्री राष्ट्रपतिं बराक ओबामाम् अमिलत्। अमेरिकादेशेन NSG MTCR चेत्येतयोः कृते भारतस्य समर्थनं कृतम्। श्रीमोदिना अर्लिङ्ग्टन् राष्ट्रियसमाधिस्थले कोलम्बिया यानदुर्घटनायाञ्च मृतजनानां समाधिस्थले श्रद्धासुमनांसि समर्पितानि। अमेरिकायां समायोजिते अन्यतमसमारोहे प्रधानमन्त्रिणे नरेन्द्रमोदिने अमेरिकापक्षतः भारतस्य 200+ सांस्कृतिक्यः प्राचीनकलाकृतयः प्रत्यर्पिताः। इमासु कलाकृतिषु धार्मिकमूर्तयः कांस्यादिनिर्मिताः कलाकृतयश्च वर्तन्ते। अपहृताः इमाः कलाकृतयः प्रायः $10 कोटि मूल्यात्मिकास्सन्ति। अन्ताराष्ट्रिययोगदिवसम् उपालक्ष्य भारतप्रशासनस्य आयुषमन्त्रालयेन राजधान्यां दिल्ल्यां स्वास्थ्यसम्पादकानां सम्मेलनं कृतम्। आयोजनेऽस्मिन् देशस्य सुपरिचिताः योगगुरवः प्रतिभागं गृहीतवन्तः। ऐषमः जूनमासस्य 21 दिनाङ्के समायोजयिष्यमाणस्य अन्ताराष्ट्रिययोगदिवसस्य विषयः युववर्गेण सह सम्पृक्तिः इति वर्तते। केरले दक्षिणपश्चिमप्रावृट् प्रवर्तते। तटवर्ति केरलारुणाचलप्रदेश दक्षिणकर्णाटकलक्षद्वीपेषु प्रचुरवृष्टिः दृश्यते। ऋतुविज्ञानविभागानुसारं वर्षेऽस्मिन् वृष्टिः सामान्यमितेः अधिका सम्भाव्यते। पञ्चवारं ग्रैंड स्लैम विजेत्री टेनिस क्रीडिका मारिया शारापोवा वर्षद्वयपर्यन्तं क्रीडितुं प्रतिबंधिता। ऑस्ट्रेलियन मुक्तस्पर्धायां प्रतिबंधित औषधसेवन कारणात् अन्ताराष्ट्रिय टेनिस महासंघेन प्रतिबंधोयं विहितः। संस्कृत भाषां जनसामान्येभ्यः शिक्षयितुं व्यवहृति पथे च नेतुं हरियाणायां पंचकुलायां 10-दिवसीयं आवासीयं शिबिरं समायोज्यते। शिबिरेऽस्मिन् हरियाणा पंजाब हिमाचल प्रदेशेभ्यः प्रायः शतसंख्याकाः प्रतिभागिनः प्रतिभागं निर्वहन्ति। शिबिरस्यास्यायोजनं संस्कृतभारतीपक्षतः कृतम्। सिद्धिदात्री, चर्चा प्रवाहान्तर्गतमेव अद्यस्माभिः विश्वभारती सम्मानभाजनीभूतं विश्वविश्रुतमेकं व्यक्तिमत्वं दर्शकानां समक्षम् उपस्थाप्यते, यस्य च सर्वे क्रियाकलापाः अनायासमेव लोकेषु चर्चाविषयत्वम् आपद्यन्ते। नूनम् एष महाजनः अल्पीयसि एव काले स्वीयविलक्षणया पद्धत्या वैदेशिकजनानपि संस्कृताध्ययनं प्रति आकर्षयितुं सुतरां प्रभवति। विश्वप्रसिद्धा पोप् गायिका मडोना अपि संस्कृतम् अध्येतुम् एनमेव सत्पुरुषं शरणं समवेता। तर्हि प्रस्तूयते शुद्ध्युपास्येन वाघरिणा वागीशशास्त्रिणा सह युवराजस्य ज्ञानमयः संवादः। महामहोपाध्यायः आचार्यो वागीशशास्त्री विश्वस्मिन्नपि विश्वे सर्वेषां मनीषिणां कृते अलौकिकः इव वर्तते।
यो हि प्राच्य प्रतीच्य उभय विधानुसंधान धारासु पारंगतः नूतनानुसंधान पथ प्रवर्तकः सकल शास्त्र चिंतकः बहुभाषा वेत्ता समालोचकः वैयाकरणः साहित्य स्रष्टा च वर्तते। काशी विद्वत् परिषदः अग्रदूतोऽसौ विश्वमञ्चे भारतीय मनीषायाः गौरवम् अनारतम् आतनोति। नमो नमः। अद्य अस्माभिः सह संवादार्थम् अत्र समुपस्थितोऽस्ति सकल संस्कृत वाङ्मयस्य कोविदः प्रोफेसर भागीरथ प्रसाद त्रिपाठीवर्यः, यो हि विश्वस्मिन्नपि विश्वे वागीशशास्त्री इति नाम्ना प्रसिद्ध्यति। महोदय, डी डी न्यूज वार्तावली पक्षतः भवतां हार्दम् अभिनन्दनम्। स्वीक्रियते। महोदय, भवता जीवनस्य द्वयशीतिसङ्ख्याकाः वसन्ताः अनुभूताः, एतेषु भवतः शैक्षणिकी यात्रा कीदृशी अवर्तत? सर्वतः प्रथमं मया वृन्दावने समधीतं, तत्र पण्डितवर्याः सीतारामाचार्याः अभूवन्, तत्र मया व्याकरणं श्रीमद्भागवतपुराणं साहित्यञ्च समधीतम्। पश्चात् वाराणस्यां पण्डित सुखदेवझामहोदयात् महोदय सकाशात्, पण्डित रघुनाथशर्म सकाशात् मया व्याकरणं समधीतम्। अस्तु महोदय, भवता समस्तेपि विश्वे संस्कृतानुरागी जनेभ्यः सरलतया संस्कृतं शिक्षयितुं सोपज्ञा प्रणाली प्रणीता। इयं प्रणाली रटनं विनैव संस्कृतशिक्षणं करोति, सुष्ठु शिक्षयति। केयं प्रणाली, कथं च भवद्भिः इयं प्रणीता? वृन्दावने मया आध्यात्मिकः अनुभवः विहितः। अस्तु। वंशीवाद्ये षट् छिद्राणि भवन्ति, एवमेव अस्माकं शरीरे अपि षट् चक्राणि भवन्ति। शोभनं नादाधारितेयं प्रणाली। अस्तु, तर्हि कथम् अत्र चक्रेभ्यः पङ्कजरूपेभ्यः स्वराः प्रकटीभवन्ति? एवं सर्वतः प्रथमम् अकारस्य मया अनुभवो विहितः। अकारः अच्युतस्य संक्षिप्तरूपः, न कदापि परिवर्तते, अन्येषां स्वराणां परिवर्तनं भवति। इकारस्य षट् परिवर्तनानि भवन्ति, उकारस्यापि षट् परिवर्तनानि भवन्ति, ऋकारस्य केवलं चत्वारि परिवर्तनानि भवन्ति। इयं प्रणाली मया वाग्योग नमोनिक् संस्कृत इत्याख्येन नाम्ना प्रसारिता। अस्माकं शरीरे वामाङ्गं चन्द्रसदृशम्। अस्तु, शीतलं शीतलम्। अस्तु, दक्षिणाङ्गं सूर्यप्रकाशः, सूर्यसन्निकाशः। अस्तु, एवम् एवमेव लौहोपि चन्द्रसङ्काशः। अस्तु, तथा च सूर्यः उष्णीभूतः शङ्करप्रतिरूपः, यथा पार्वत्याः आकर्षणं शङ्करं प्रति भवति, सैव वामाक्षरस्य आकर्षणं दक्षिणस्वरेण सह भवति, दक्षिणस्वरेण सह सञ्जायते। वामाक्षरस्य परिवर्तनं भवति, दक्षिणस्वरस्य परिवर्तनं न भवति, स्थायित्वं दक्षिणस्वरस्य। अस्तु महोदय, भवद्भिः व्याकरणं, न केवलं व्याकरणम् अपि तु तन्त्रं रचितं, तत्रैव इतिहास अनुसन्धानादिविषयकं विषयेषु अपि भवता लेखनं कृतम्। एतद् अतिरिच्य भवता कथासंवर्तिका, तत्र हि पञ्चतन्त्रहितोपदेशसन्निभानां कथानां पुनरुज्जीवनं कृतं, तत्र किं वैशिष्ट्यं, कथं भवद्भिः एतत् उद्भूतं? प्रथमतः मया कश्चित् अंशः सुभाषितस्य गृहीतः, तं कथांशम् आधृत्य कथा रचिता। यथा भ्राता प्रथमा कथा वर्तते, एवं तर्हि नभारा पर्वताभारा नभारा सप्तसागराः, नभारा पर्वताभारा नभारा सप्तसागरा न सम्भारा सप्तसागरा, पृथ्वी भणति कञ्चित् प्रति, ममोपरि पर्वताः सन्ति सागराः सन्ति
किन्तु भारस्वरूपा न सन्ति, ते भारभूता न सन्ति, निन्दका हि महाभारा, ओहो, तथा विश्वासघातका, विश्वासघातस्य, विश्वासघातस्य शोभनम्। इदं श्रूयते यत् अमेरिका देशस्य प्रसिद्धा पॉप रॉक गायिका अभिनेत्री च मेडोना अपि भवता सह संस्कृतोच्चारण विषये धृतसंपर्कः आसीत्, कथं तया संपर्कः साधितः? एकः UNI सम्पादकः मत्पार्श्वं समागतः, अस्तु, तर्हि सः यन्त्रं गृहीत्वा मत्पार्श्वम् आगतः, भणितवान् श्रूयताम् अयं स्तवः शङ्कराचार्यस्य मेडोना महोदया महोदयया गीतः, अस्तु, अत्र तावत् त्रुट्याः गवेष्यन्तां गीते गीते त्रुट्यः गवेष्यन्तां, मया त्रुट्यः गवेषिता, महाप्राणस्य महाप्राणानाम् अक्षराणां स्थाने अल्पप्राणाः अल्पप्राणभूतानि अक्षराणि गीतानि तया, अस्तु, वन्दे गुरूणां चरणारविन्दं, तर्हि तया गीतं, तर्हि गीतं वन्दे गुरूणां चरणारविन्दं पॉप गायिका खलु सा वन्दे गुरूणां चरणारविन्दं। अशुद्धं संस्कृतम् उच्चारणमपि अशुद्धं, तर्हि मया समालोचितं तेन प्रकाशितं सर्वत्र, अस्तु, आङ्ग्लभाषा समाचारपत्रेषु, तर्हि तैः समिधीतं, तर्हि तैः दूरभाषेण सम्पर्काः संस्थापिताः, कथं तत्र त्रुट्यः सन्ति, मया प्रतिपादितम् एवं भूताः त्रुट्यास्तत्र सन्ति, तया कथितं यत् कति दिनैः कति दिन दिनेभ्यः मया शुद्धं उच्चारणं कर्तुं शक्यते, ओ कृपया गीयतां तद् गीतं दूरभाषे एव, दूरभाषे, अस्तु, तर्हि मा गीतं वन्दे गुरूणां चरणारविन्दे, आश्चर्यचकितः, अहम् आयास्यामि। जनसामान्यानाम् आक्षेपः वर्तते यत् संस्कृतभाषा कृत्रिमा भाषा अस्ति, एषा जनसामान्येषु नैव उद्भूता अपि तु विद्वद्भिः आरोपिता इति, अत्र भवतः किम् अभिमतं? संस्कृतस्य धाराद्वयं, धाराद्वयं, पाणिनीयकाले संस्कृतं लोकभाषा आसीत्, तेन भाषापदेन संस्कृतस्य समुच्चारणं कृतं, छन्दः पदेन वैदिकभाषायाः समुच्चारणं कृतं, संस्कृतस्य समुच्चारणं न कृतं पाणिनिना, तर्हि भाषा सर्वत्रैव प्रचारिता आसीत्, उत्तरदिशि कीदृशं संस्कृतं दक्षिणदिशि कीदृशं संस्कृतम् इति सम्यक् प्रतिपादितं तेन, यदि जनभाषा नासीत् कथं तेन प्रतिपादितं भवेत्, नाम जनभाषा आसीत्, जनभाषा आसीत्। मान्यमहोदयेन श्रीवागीशशास्त्रिणा विविधवैश्विकविषयेषु अनुसन्धानकार्यं संस्कृतदृशा सम्पादितं, परं सम्प्रत्यसौ स्वयमेव जनानाम् अनुसन्धेयः समृद्धो अस्ति। अस्माभिः सार्धं संवादार्थं भवता निज बहुमूल्यसमयः समर्पितः, एतदर्थं भवते अकैतवं कार्तज्ञं समर्पयामि। DD न्यूस् पक्षतः भवते भूरि भूरि धन्यवादः। सुनील, वागीशशास्त्रिवर्येण सह संवादक्रमे ज्ञातमिदं यत् अन्ताराष्ट्रियस्तरे महान् लोकसमवायः संस्कृतम् अध्येतुं कियान् उत्साहान्वितः। इत्थमेव महती उत्कण्ठा योगप्राणायामसन्दर्भेऽपि आविश्वं परिलक्ष्यते। सत्यमिदं, संस्कृतस्य योगस्य च एकत्र शोभनः विशिष्टः समावेशः अद्यतने अस्मदीये शिक्षणक्रमेऽपि पदम् आदधाति। पश्यामस्तावत्। अभिवादयेऽहम्। धर्मार्थ काम मोक्षाणाम् आरोग्यम मूल कारणम्, और संपूर्ण आरोग्य प्राप्त किया जा सकता है योग से। योग क्या है? योग स्वस्थ सुखी जीवन जीने की सरल एवं प्रभावशाली विधि है। योग का अर्थ है
योजयतीति योगः अर्थात जोड़ना। शरीर मन और आत्मा को जोड़ने का काम करता है योग, और योग की आत्मा है प्राणायाम। हम इसे ऐसे भी समझ सकते हैं, जिस प्रकार शरीर की बाहरी शुद्धि के लिए स्नान जरूरी है, ठीक उसी प्रकार से आंतरिक अंगों के लिए प्राणायाम महत्वपूर्ण है। और आज के हमारे संस्कृत शिक्षण का विषय है शारीरिक स्वास्थ्य एवं योग। तो शुरू करते हैं अपने पहले वाक्य से। योगः एकः परिपूर्णः व्यायाम विधिः वर्तते। योगः एकः परिपूर्णः व्यायाम विधिः वर्तते। योग केवल शारीरिक स्वास्थ्य का ही माध्यम नहीं है, अपितु यह मन, शरीर और भावनाओं को संतुलित करने की एक कला है, जिसमें आसन, प्राणायाम, ध्यान आदि प्रक्रियाओं का समावेश होता है। अब है अगला वाक्य। योगेन प्राणायामेन च अस्माकं श्वसन तंत्रम स्वस्थम सुदृढ़म च भवति। योगेन प्राणायामेन च अस्माकं श्वसन तंत्रम स्वस्थम सुदृढ़म च भवति। श्वसन तंत्रम अर्थात श्वास प्रश्वास प्रणाली, और इसी श्वसन क्रिया को सम्यक प्रकार से नियंत्रित और संचालित करने की विधि है प्राणायाम। स्वस्थ तन के लिए स्वस्थ मन जरूरी है, और स्वस्थ मन के लिए जरूरी है योगाभ्यास। और यही है हमारा अगला वाक्य। मनः शरीरयोः स्वास्थ्य हेतुः योगः आवश्यकः। मनः शरीरयोः स्वास्थ्य हेतुः योगः आवश्यकः। नियमित योग करने से हम मानसिक तनाव, चिंता, घबराहट, क्रोध जैसे मानसिक विकारों पर पूरी तरह से नियंत्रण पा सकते हैं। अब है हमारा अगला वाक्य। योगेन रोग संक्रमण वारिणी रोग प्रतिरोध क्षमता संवर्धते। योगेन रोग संक्रमण वारिणी रोग प्रतिरोध क्षमता संवर्धते। रोग संक्रमण वारिणी अर्थात संक्रामक रोगों से रक्षा करने वाली। योग से शरीर की प्रतिरोधक क्षमता बढ़ती है, और यही प्रतिरोधक क्षमता हमारे आसपास के रोगकारक विषाणुओं से लड़कर हमें रोगी होने से बचाती है। इतना ही नहीं, योग से कई बीमारियों का निदान भी संभव है। प्राणायाम योगाभ्याम रक्तचाप, मधुमेह, हृदरोग आदि घातक रोगेभ्य संरक्षण भवति। योग और प्राणायाम से मधुमेह, रक्तचाप और हृदय संबंधी रोगों से भी हमेशा दूर रहा जा सकता है। और इतना ही नहीं, वजन नियंत्रण करने के लिए भी योग और प्राणायाम सहायक सिद्ध होते हैं। 21 जून को पूरे विश्व में योग दिवस मनाया जा रहा है। इस अवसर से प्रेरणा लेकर आप भी अपने जीवनचर्या में योग को स्थान दें, और स्वस्थ तन और स्वस्थ मन पाने की दिशा में कदम बढ़ाएं। योगाभ्यास के साथ साथ संस्कृताभ्यास भी चलता रहे। आज के लिए बस इतना ही। आप देखते रहिए वार्तावली। नमोस्तु, शुभम भवतु। सिद्धिदात्री जानासी, मया अपि योग प्राणायामो अभ्यस्यते। सुनील, प्राणायामस्तु त्वया अभ्यस्तः, तर्हि दीर्घश्वसनं कुरु, गहनश्वसनं कुरु। श्वासं चैनं तावन् निरोधय यावन्न मया गीतानुवाद स्पर्धा विजेतृणाम उद्घोष्यते। निरोधय निरोधय। दर्शकाः, तेरी आँखों के सिवा दुनिया में रखा क्या है इति गीतस्य अनुवाद स्पर्धायां अस्मदीयः अद्यतनो विजेतास्ति इंदौरनगरात् श्री मनोहरः जोशी। ढले मेरा जीना मेरा मरना इनी पलकों के तले। घोषितम्। हं हो, वर्धाप्यते भवान्। आनंद विषोयम्। अमुना विजेत्रा तु द्वितीय वारं स्पर्धेयं विजितास्ति। साम्रेडं हार्दानि अभिनंदनानि भवते। Mama ji।
कृतम् अभिनवस्पर्धागीतस्य विषयः। अभिनवमिदं गीतं किञ्चित् असाधारणं वर्तते। बालाश्च यत्र एकत्रीभवन्ति तत्रिदम् अवश्यम् आकर्ण्यते। मन्ये बालप्रियमेव गीतम्। एवमेव प्रथितस्य गीतकारस्य गुलजारस्य ललितशब्दकुसुमैः सुशोभितमिदं श्रुतिमधुरं गीतं सुमनोहरनादझङ्कृतमस्ति। अस्य च सङ्गीतं सज्जयति राहुलदेव बर्मन्। मासूम इति हिंदी चलचित्रस्य बालानन्दकरं गीतमिदं भवद्भिः स्पर्धकैः जून मासे 20 दिनाङ्कं यावत् संस्कृतभाषायाम् अनूद्य प्रेषणीयम्। अवधीयतां स्पर्धानिर्णयः जून मासीये 25 दिने वार्तावल्याः वार्षिकाङ्के घोषयिष्यते। सज्जीभूय त्वर्यतां गीतानुवादाय सम्प्रति च भवतां केषाञ्चन पत्राणाम् उल्लेखवेला। श्रीशः देवपुजारी अभिधत्ते संस्कृतस्य कार्यक्रमः बलिपशुः अस्ति इति ज्ञायते। मध्ये मध्ये समयपरिवर्तनं कृत्वा दर्शकानां संख्या न्यूनीकरणीया। अनन्तरं वक्तव्यं यत् संस्कृतकार्यक्रमम् अल्पजनाः पश्यन्ति इति षड्यन्त्रं केनापि रचितम् इति भासते। महोदय, अनेन पत्रेण भवतां कार्यक्रमं प्रति यत् प्रेम तत्तु सुतरां परिलक्षितम्। किन्तु वयम् अत्र वक्तुम् इच्छामः यत् अपरिहार्यकारणेनैव समयपरिवर्तनं भवति, कस्यापि षड्यन्त्रम् इति तु नैव वक्तुं शक्यते। पत्रानुरागोऽयम् आयत्यामपि एवमेव वर्धमानः स्यात् इत्येव काङ्क्षते अस्माभिः भवदनुग्रहकाङ्क्षिभिः। मङ्गलादिन्याः अस्याः माङ्गलिकवार्तावल्याः माङ्गल्यपूर्ण अयम् अङ्कः इदानीम् अवसानम् आपन्नः। निःशेषमपि भवतां जीवनं मङ्गलमातनोतु, अमङ्गलञ्च न कुत्रचिदपि सूचिकाग्रमात्रमपि स्थानमधिगच्छतु इति विनिवेद्य विरमामः। शुभं भूयात्। नमो नमः। मङ्गलम् उदकमङ्गलम् अग्निमङ्गलम्।